प्रथमस्कन्धः अथ पंचदशोऽध्यायः 15th chapter रागं शिवरञ्जनी। सूत उवाच एवं कृष्णसखकृष्णो भ्रात्रालाख्या विकल्पितः नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षितः शोकेन शुष्यद्वदन कृत्सरोजो हतप्रभः विभुं तमेवानुध्यायन् नाशक्नोत् प्रतिभाषितुं कृष्णेन संस्तभ्य शुचः पाणिना मृज्य नेत्रयोः परोक्षेण समुन्नत्य प्रणयोत्कण्ठ्यकातरः सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह बाष्पगद्गदया गिरा। अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे अपहृतं तेजः देवविस्मापनं महत् यस्य क्षणवियोगेन लोको अप्रियदर्शनः उक्तेन रहितो ह्येष मृतकः प्रोष्यते यथा यत्संश्रया द्रुपदगेहमुपागतानां राज्ञां स्वयंवरमुखे स्मरदुर्मदानां तेजोहृतं खलु मया विगतस्य मत्स्यः सञ्जीकृतेन धनुषादिगता च कृष्णा यत्सन्निधावहमुखण्डवमग्रयेण इन्द्रं च सामरगणं तरसा विचित्य लब्धा सभामय कृताद्भुतशिल्पमाया दिग्भ्यो हरन् नृपतयो बलिमध्वरेते यत्तेजसा नृपशिरोऽङ्घ्रिमहन्मखाते आर्योऽनुजस्तव गजायुत सत्त्ववीर्यः तेनाहृता प्रमथनाथ मखाय भूपा यन्मोचितास्तदनयन् बलिमध्वरेते पत्यास्तवादिमखक्लिप्त महाभिषेक श्लाघिष्टचारुकमरं कितवै सभायां स्पृष्टं विकीर्य पदयो पतिताश्रुमुख्या यस्तन् स्त्रियो कृतहतेश विमुक्तकेशाः यो नो जुगोपवनमेत्य दुरन्तकृशाद् दुर्वाससोऽरिरचात् अयुताग्रभुक्यः शाकानशिष्टमुपयुज्य यतस्त्रिलोके तृप्ताम् अमंस्तसलिले विनिमग्नसङ्गः यत्तेजसा भगवान् युधिशूलपाणिः विस्पादि स गिरिजोऽस्त्रमदान् निजं मे अन्येऽपि चाहमुनैव कलेवरेण प्राप्तो महेन्द्र भवने महदासनार्धम् तत्रैव मे विहरतो भुजदण्डयुग्मम् गाण्डीव लक्षणमरातिवधाय देवाः सेन्द्राशिताय दनुभावितमाजमीड तेनाहमद्यमुषितः पुरुषेण भूम्ना यद्बान्धवः कुर्बलाब्धिमनन्तवारम् एको रथेन तदरेकम् अधार्यसत्त्वं प्रत्याहृतं बहुधनं च मया परेषां तेजास्पतं मणिमयं च हृतं शिरोभ्यः यो भीष्मकर्ण गुरुशल्य च मुष्पदभ्रराजन्यवर्ग्यरथमण्डलमण्डितासु अग्रे च रोममविभोरतयूतपानामायुर्मनांसि चतुषा सह ओज आक्षत यद्दोषुमा प्रणीतं गुरुभीष्मकर्ण नक्त्रित्विगर्तशलसैन्दव बाह्लिकाद्यैः अस्त्राण्यमोघमहिमानि निरूपितानि नोपस्पृशोर्नृहरिदास विवासुराणि सौत्ये मृतः कुमतिनात्मद ईश्वरो मे यत्पादपद्मम् अभवाय भजन्ति भव्याः मां श्रान्तवाहमरयो रतिनो भुविष्टम् नः प्रागरद्यनु यदनुभावनिरस्तचित्ताः नर्मानुदाररुचिर स्मृतशोभितानि हे पार्थ हे अर्जुन सखे कुरुन ननेति सञ्जल्पितानि नरदेव हृदि स्पृशानि स्मर्तुल्लुटन्ति हृदयं मम माधवस्य शय्यासनाटन विकथन भोजनादिषु ऐक्याद्वयस्य ऋतवानिति विप्रलब्धः सख्युः सखेव पृथुवस्तनयस्य सर्वं सेहे महान् महितया कुमुतेरघम्
मे सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अद्वन्युरुक्रम परिग्रहमङ्गरक्षन् गोपैः असद्भिरबलेव विनिर्चितोऽस्मि तत्त्वयि धनुस्त इषवः सरथो हयास्ते सोऽहं रति नृपतयो यत आनमन्ति सर्वं क्षणेन तदभूत सदीश रिक्तम् भस्मन्हुतं कुहकरादमिवोक्तनूष्या राजन् त्वया विपृष्टानां सुहृदां सुहृत्पुरे विप्रशाप विमूढानां निघ्रता मुष्टिभिर्मितः वारुणी मदिरां पीत्वा मदोन्मथितचेतसाम् अजानतामिवान्योन्यं चतुःपञ्चावशेषिताः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मितो निघ्नन्ति भूतानि भावयन्ति च यन्मितः जलोकसां जने यद्वन् महान्तो दन्त्यनीयसः दुर्बलान् बलिनो राजन् महान्तो बलिनो मितः एवं बलिष्ठैर्यद्भिः महद्भिरितरान् दिपुः यदोन्यदिपुरन्योन्यं भूभारान् सञ्जहारः देशकालार्थयुक्तानि वित्तापोपशमानि च हरन्ति स्मरतश्चित्तं गोविन्दाभिहितानि मे सूत उवाच एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहं सौहार्देनातिगाढेन शान्त आसीत् विमला मतिः वासुदेवाङ्ग्यनुध्यान परिबृंहितरंहसा भक्त्या निर्मतिताशेष कषाय दिशनोऽर्जुनः गीतं भगवता ज्ञानं यत्तत् सङ्ग्राममूर्धनि कालकर्मतमोरुद्धं पुनरद्यगमद्विभुः विशोको ब्रह्म सम्पत्त्या सञ्चिन्नद्वैत संशयः लीनः प्रकृतिनैर्गुण्यात् अलिङ्गत्वादसम्भवः विशम्य भगवन्मार्गं संस्थाम्य यदुकुलस्य च स्वपथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः प्रताप्यनुसृत्य धनञ्जयोदितं नाशं यदूनां भगवद्गतिं च ताम् एकान्तभक्त्या भगवती अधोक्षजे विवेशितात्मो परराम संश्रितेः यया हरद्भुवो भारं तां तनुं विजहावजः कण्टकं कण्टकेनेव द्वयं चापीशितुः समं यथा मत्स्यादिरूपाणि दत्ते जज्ञाद् यथा नटः भूभारक्षपितो येन जहौ तच्च कलेवरम् यदा मुकुन्दो भगवान् इमामहे जहौ स्मतन्वा श्रवणीय सत्कथः तदा हरेव अप्रतिबुद्धचेतसामधर्महेतुः कलिः अन्ववर्तत युधिष्ठिरः तत्परिसत्पणं बुधः पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभ अनृतजिह्व हिंसनाद्ये अधर्मचक्रं गमनाय पर्यधात् स्वराट् पौत्रं विनयनम् आत्मनः सुसमं गुणैः तोयने व्यापतिं भूमेः अभ्यसिञ्जद्गजाह्वये मथुरायां तथा वज्रं शूरसेनपतिं ततः राजापत्यां निरूप्येष्टिम् अग्नीन् अपिपदीश्वरः विसृज्य तत्र तत्सर्वं दुकूलवलयादिकं निर्ममो निरहङ्कारः सञ्छिन्नाशेषबन्धनः वाचं जुहाव मनसि तत्प्राणहितरे च तं मृत्युः अपानं सोत्सर्गं तं पञ्चत्वे ह्यहो यजो हवीत् त्रित्वे हुत्वा तवञ्चत्वं तच्चैकत्वे जुहोन्मुनिः सर्वम् आत्मनि जुहवीत् ब्रह्मण्यात्मानमव्यये क्षीरवासानिरारः बद्धवाङ्मुक्तमूर्धजः दर्शयन्नात्मनो रूपं जडोन्मत्तपिशाचवत् अनपेक्षमानः निरगाद अशृण्वन् बधिरो यदा उदीचीं प्रविवेशाय गतपूर्वा महात्मभिः हृदि ब्रह्म परं ध्यायन् आवर्तेत यतो गतः सर्वे तमनुनिर्जग्मुः भ्रातरः कृतनिश्चयाः कलिना अधर्ममित्रेण दृष्ट्वा स्पृष्टाः प्रजा भुवि
ते साधु कृतम सर्वार्थान् ज्ञात्वा आत्यन्तिकमात्मनः मनसा धारयामासुः वैकुण्ठचरणाम्बुजं मनसा धारयामासुः वैकुण्ठचरणाम्बुजं तद्ध्यानोद्रिक्तया भक्त्या विशुद्धदिशनाः परे तस्मिन् नारायणपदे एकान्तमतयो गतिम् अवापुः दुरवापां ते असद्भिर्विषयात्मभिः विधूतकल्मषास्थाने विरजेन आत्मनैव हि विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं ययौ द्रौपदी च तदाज्ञाय पतीनाम् अनपेक्षतां वासुदेवे भगवती एकान्तमतिरापदं यश्रद्धयै तद्भगवत्प्रियाणां पाण्डोसुतानाम् इति सम्प्रयाणं शृणोति अलं स्वस्त्यजनं पवित्रं लब्ध्वा हरौ भक्तिमुपैति सिद्धिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पाण्डवस्वर्गारोहणं नाम पंचदशोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पाण्डवस्वर्गारोहणं नाम पंचदशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।